नारायणा अखिलगुरो भगवन्नमस्ते नारायणीयम् दर्शकम्बद् स्थितस कमलोद्भवः तव हि नापि पङ्गेरुहे हुदस्तिददमम् बुदौ उदितमित्यनालोकयन् तदीचणकुतूहलात् प्रतिदिशम् विवृत्ताननः चतुर्वदनतामकाद् निगसदष्टदृष्ट्यम्बुजाम् मखानवभिघूर्णिथम् कमलमेव तत् केवलम् विलोक्य तदुपाश्रयम् भवतनुम् तु नालोकयन् कयेश कमलोदरे महदिनिस्सहायो ह्यहम् कुदस्त्युदिदमम् भुजम् समजनिधि चिन्तामघात् अमुष्यटि सरोरुरुरुरुरुरुरुरुरुरुगः किमपि कारणम् सम्भवेद् यदि स्म सकलु स्वयोगबलविद्यया समवरूढवान् प्रौढदीः त्वदीयमतिमोहनम् न तु कले दृष्टवान् तदः सकलनालिका विकरमार्गको मार्गयन् प्रयस्य शदवल्सरम् किमपि नैव सन्दृष्टवान् निवृत्त्य कमलोधरे सुगनिषण्ण एकाग्रधीः समाधिबलमाददे भवदनुग्रहैकाग्रही चतेन परिवत्सरैः दृढसमाधिबन्धो लसत् प्रबोध विशदीकृतः स खलु पत्मिनी सम्भवः अतृष्टचरमल्बुदम् तव हि रूप मन्दर्दृशा विचष्ट परितुष्टदीहि भुजगभोगभागाशयम् किरीडमकुटोलसत् खडकहारकेयूरयुक् मणिस्फुरिद मे कलाय गलतलोलसत्पौस्तुभम् बभुस्तदयि भावये कमलजन्मने दर्शितम् श्रुति प्रकरदर्शित प्रचुर वै हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्वदियमाशु मे भुवन निर्मितौ कर्मढाम् इति द्रुहिणवर्णित सुगुणभङ्गिमा पाहि माम् लभ स्व गृहाणमदनुग्रहम् कुरुतपच्च भूयो विदे भवत्व किल सातनी मयि च बत्युरत्युत्कटेधी उधीर्य गिरमाददाः उदितचेदसं वेदसम् शतम् कृतपास्तदः स खलु दिव्यसंवत्सरान् अवाप्य च बलं। च पूर्वाधिकम् उदीच्य किलकम्बिदम् पयसि पङ्गजम् वायुना भवद्बलविचुम्पिदः पवनपादसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह अकल्प्य भुवनत्रयीम् प्रजा प्रजानुर्मितौ तदा विदकृपाबरो गुरुमरुत्पुरादीश्वर त्वमाशु परिपाहि माम् गुरुदयोचिदैत्री चिदैः नारायणा अखिल भगवन्नमस्ते हरे कृष्ण